इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् ऑपरेशन सिन्दूर इत्यनेन आतंकवादस्य विषये भारतस्य शून्यसहिष्णुता नीतेः दृढः वैश्विकसन्देशः प्रेषितोऽस्ति। श्रीनारायणगुरुवर्यस्य महात्मागान्धिवर्यस्य च ऐतिहासिकं वार्तालापं भारतस्य स्वातन्त्र्य आन्दोलनाय नूतनां दिशाम् अयच्छदिति प्रधानमन्त्री उक्तवान्। अमेरिकादेशस्य राष्ट्रपतिनः युद्धविरामस्य घोषणायाः अनन्तरमपि ईरानदेशः क्षिपणिप्रहारं कृतवानिति इस्रायेलदेशः आरोपितवान्। श्वस्तनादारभ्य सम्पूर्णे वायव्यभारते वृष्टिः वर्धिष्यते इति ऋतुविज्ञानविभागस्य पूर्वानुमानमस्ति। मध्यप्रदेशे प्रचण्डवृष्टिः भविष्यति च सम्भाव्यते। अपि च एंडरसन तेंडुलकर क्रिकेट चषक क्रीडायां लीड्स नगरस्य हेडिंग्ले क्रिकेट क्रीडाङ्गणे प्रथमनिकषस्पर्धायाः पञ्चमे अन्तिमे च दिने इंग्लैण्डदेशेन भारतं विरुध्य विनयिवहानौ 17 धावनाङ्काः सन्ति विरचिताः। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अकथयत् यत् ऑपरेशन सिन्दूर इत्यनेन आतंकवादेति विषये भारतस्य शून्यसहिष्णुता नीतेः प्रबलं वैश्विकञ्च सन्देशं प्रेषितमस्ति। सः अवदत् यत् भारतीयनागरिकेभ्यः हानिं प्रदातारं कुत्रापि स्थानं सुरक्षितं नास्तीति भारतं स्पष्टम् अकरोत्। अद्य नवदेहलीनगरे भारतस्य महान् आध्यात्मिक नैतिक नेतृभ्यां श्री नारायणगुरु महात्मा गान्धी इत्येतयोः मध्ये आयोजितस्य ऐतिहासिक संवादस्य शतवार्षिक उत्सवे प्रधानमन्त्री भाषणं कुर्वन् आसीत्। दुनिया ने ये भी देखा है कि भारत का सामर्थ्य क्या है। ऑपरेशन सिंदूर आतंकवाद के खिलाफ भारत की कठोर नीति को दुनिया के सामने एकदम स्पष्ट कर दिया है। हमने दिखा दिया है कि भारतीयों का खून बहाने वाले आतंकियों के लिए कोई भी ठिकाना सुरक्षित नहीं है। आज का भारत देश हित में जो भी हो सकता है और जो भी सही है उसके हिसाब से कदम उठाता है। आज सैन्य जरूरतों के लिए भी भारत की विदेशों पर निर्भरता लगातार कम हो रही। हम डिफेंस सेक्टर में आत्मनिर्भर हो रहे हैं और इसका प्रभाव हमने ऑपरेशन सिंदूर के दौरान भी देखा है। हमारी सेनाओं ने भारत में बने हथियारों से दुश्मन को 22 मिनट में घुटने टेकने के लिए मजबूर कर दिया। मुझे विश्वास है आने वाले समय में मेड इन इंडिया हथियारों का डंका पूरी दुनिया में बजेगा। सः अवदत् यत् केरलस्य शिवगिरिमठे एकशताब्देः पूर्वं श्रीनारायणगुरु महात्मा गान्धी इत्येतयोः मध्ये जातेन ऐतिहासिकसंवादेन स्वातन्त्र्य आन्दोलनाय नूतना दिशा दत्ता। आज समाज का हर वर्ग हर तबका एक आत्मविश्वास के साथ विकसित भारत के सपने को उसमें अपना योगदान दे रहा है। स्वच्छ भारत मिशन, पर्यावरण से जुड़े अभियान, अमृत सरोवर का निर्माण, मिलेट्स को लेकर जागरूकता जैसे अभियान, हम जन भागीदारी की भावना से आगे बढ़ रहे हैं। 140 करोड़ देशवासियों की ताकत से आगे बढ़ रहे हैं। सः इत्यपि अवदत् यत् शतवर्षपूर्वं यदा जनाः सामाजिकदुराचारान् विरुध्य वक्तुं भीतिमनुभवन्ति स्म तदा श्रीनारायणगुरुः सत्येन, सेवया, सौहार्देन, समानतया, प्रगाढविश्वासेन च जनानां मार्गदर्शनम् अकरोत्। श्री मोदी अवदत् यत् प्रेरणैषा राष्ट्रं सबका साथ सबका विकास इत्यस्य मार्गे निरन्तरतया प्रेषयन्त्यस्ति। अमेरिकादेशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन युद्धविरामस्य घोषणायाः अनन्तरमपि ईरानदेशः क्षेपास्त्राणां प्रक्षेपणं कृतवानिति इस्रायेल रक्षाबलम् उद्घोषयत्। IDF इत्यनेन ईरानदेशात् नूतनं बैलिस्टिक क्षिपणिप्रक्षेपणं प्रक्षिप्तमिति ज्ञातम्। उत्तर इस्रायेलप्रदेशे सायरन इत्यस्य नादश्च अभवत् इत्यपि तेनोक्तम्। ईरानदेशेन सह द्वैपाक्षिकयुद्धविरामाय इस्रायेलदेशः सहमतः इत्युक्तेः कश्चित् कालानन्तरमेव एतत् जातम्। इस्रायेलदेशस्य प्रसारमाध्यमाः अवदन् यत् रक्षामन्त्री इस्रायेल काट्ज़ इत्येषः ईरानदेशस्य राजधान्यां तेहरान नगरे तीव्र आक्रमणाय आदेशं दत्तवान्। ईरानदेशः अमेरिका कतर देशयोः
मध्यस्थतया कृतस्य युद्धविरामस्य उल्लङ्घनम् अकरोत् इति आरोपम् आरोपितवान्। तत्सम्बद्धे विकासे ईरानस्य उपविदेशमन्त्री कतारदेशं प्रति कार्तज्ञभावान् प्रकटितवान्, यतोहि सः अस्मिन् क्षेत्रे युद्धं निवारयितुं साहाय्यं कृतवान् इति। इतः पूर्वम् इस्रायेलदेशः अमेरिकायाः राष्ट्रपतिनः डोनाल्ड ट्रम्प इत्यस्य ईरानदेशेन सह युद्धविरामस्य प्रस्तावं स्वीकृतवान् आसीत्। प्रधानमन्त्री बेंजामिन नेतन्याहू इत्यस्य कार्यालयात् प्राप्ते वक्तव्ये तेहरान क्षेत्रस्य परमाणु बैलिस्टिक क्षिपणी आपदायाः निवारणस्य लक्ष्यं प्राप्य सः युद्धविरामाय सहमतः अभवत् इति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सौम्येव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। ऑपरेशन सिन्धु इत्यस्यान्तर्गतम् ईरानदेशात् 95,200 भारतीयनागरिकाः गृहं प्रत्यानीताः। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः उक्तवान् यत् अद्य प्रातः काले ईरानदेशस्य मशाद नगरात् विशेषविमानेन 92,200 भारतीयनागरिकाः नवदेहलीनगरं प्राप्तवन्तः इति। भारतीयवायुसेनायाः C-17 विमानेन अपि ऑपरेशन सिन्धु इत्यस्य अन्तर्गतम् इस्रायेलदेशात् 65,100 भारतीयाः नागरिकाः निष्कासिताः। प्रत्यागतानां नागरिकाणां स्वागतं सूचना प्रसारण संसदीय कार्यराज्यमन्त्री डॉक्टर एल मुरुगनः अकरोत्। तेनोक्तं च यत् यात्रिकाः 22 भिन्नराज्येभ्यः सन्ति, ते च सर्वे अतीव प्रसन्नाः सन्तीति। Second aircraft from Israel came here. Almost 165 passengers are landed here. We welcome to them. And these 165 passengers from various 22 state peoples are there. They are all students and various work they are doing. Our government's priority, our Prime Minister Shri Narendra Modi ji's priority is to that wherever the war situation is there, or our Indians and our Indian diaspora peoples are struck, to evacuate, our priority, our Prime Minister's priority to evacuate them to safely to our nation, safely to our country. उपराष्ट्रपतिः जगदीप धनखडः अद्य अवदत् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः सर्वकारस्य गतानि 10 वर्षाणि आर्थिकवृद्धेः अभूतपूर्वसंरचनायाः च दृष्ट्या ऐतिहासिकानि आसन्। बिहारस्य मुजफ्फरनगरे एकस्मिन् कार्यक्रमे सम्बोधयन् धनखडः अवदत् यत् आर्थिकवृद्धेः दृष्ट्या भारतं शक्तियुत अर्थव्यवस्थासङ्घस्य 11तः चतुर्थस्थानं प्राप्य जगति बृहत्तमां प्रगतिम् अकरोदिति। केन्द्रीय वित्तमन्त्री निर्मला सीतारामनः अवदत् यत् विनिर्माणस्य समर्थनाय, निर्यातस्य प्रोत्साहनाय च शुल्कं न्यूनीकृत्य व्यापारस्य भारं न्यूनीकर्तुं सर्वकारः अनेकान् उपायान् अकरोदिति। अद्य नवदेहलीनगरे एक्सिम् बैंक ट्रेड कॉन्क्लेव इत्येतं सम्बोधयन्ती श्रीमती सीतारामनः अवदत् यत् देशस्य आहत्य निर्यातराशिः 25,800 बिलियन परिमितं $US इति सार्वकालिकम् उच्चत्वम् अवाप्नोत्। पूर्ववर्षस्य अपेक्षया 6% वृद्धिं च अवाप्नोत् इति मन्त्री अवदत्। ऋतुविज्ञानविभागेन पूर्वानुमानं कृतमस्ति यत् श्वस्तनादारभ्य सम्पूर्णे वायव्य भारते वृष्टिः वर्धिष्यते, मध्यप्रदेशे च प्रचण्डवृष्टिः भविष्यति इति सम्भाव्यते। एण्डरसन तेण्डुल्कर क्रिकेट चषक स्पर्धायाम् इंग्लैंड देशः कश्चित् कालात् पूर्वं लीड्स नगरस्य हेडिंग्ले क्रिकेट क्रीडाङ्गणे प्रथम निकष क्रीडायाः पञ्चमे दिने भारतं विरुध्य विनैव हानौ 17 धावनाङ्कान् अरचयत्। आतिथेय इंग्लैंड देशः 170 धावनाङ्कानां लक्ष्यम् अनुधावति। अन्ते मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् ऑपरेशन सिन्दूर इत्यनेन आतङ्कवादस्य विषये भारतस्य शून्य सहिष्णुता नीतेः दृढः वैश्विक सन्देशः प्रेषितोऽस्ति। श्री नारायण गुरुवर्यस्य महात्मा गान्धीवर्यस्य च ऐतिहासिकं वार्तालापं भारतस्य स्वातन्त्र्य आन्दोलनाय नूतनां दिशाम् अयच्छत् इति प्रधानमन्त्री उक्तवान्। अमेरिकादेशस्य राष्ट्रपतिनः युद्धविरामस्य घोषणायाः अनन्तरमपि ईरानदेशः क्षिपणिप्रहारं कृतवान् इति इस्रायेलदेशः आरोपितवान् इति वार्ताः।